श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 53 सर्गः। पौरकार्यकरणे लक्ष्मणस्योपदेशः। लक्ष्मणस्य तु तद्वाक्यं निशम्य परमाद्भुतं सुप्रीतश्चाभवद् रामः वाक्यं एतदुवाचः। दुर्लभस्त्वीदृशो बन्धुः अस्मिन् काले विशेषतः यादृशस्त्वं महाबुद्धे मम सौम्यमनोनुगः। यच्च मे हृदयं किञ्चित् वर्तते शुभलक्षण तन्निशामय च श्रुत्वा कुरुष्व वचनं मम। 4 दिवसाः सौम्य कार्यं पौरजनस्य वै अकुर्वाणस्य सौमित्रे तन्मे मर्माणि कृन्तति। आहूयन्तां प्रकृतयः पुरोधा मन्त्रिणस्तथा कार्यार्थिनश्च पुरुषाः स्त्रियश्च पुरुषर्षभा। पौरकार्याणि यो राजा न करोति दिने दिने संवृते नरके घोरे पतितः नात्र संशयः। श्रूयते हि पुरा राजा नृगो नाम महायशाः बभूव पृथिवीपालः ब्रह्मण्यः सत्यवाक् शुचिः। स कदाचित् गवां कोटिः सवत्साः स्वर्णभूषिताः नृदेवो भूमिदेवेभ्यः पुष्करेषु ददौ नृपः। ततः संगाद्गता धेनुः सवत्सा स्पर्शिता नघा ब्राह्मणस्याहिताग्नेश्च दरिद्रस्योञ्छवर्तिनः। स नष्टां गां क्षुधार्तो वै अन्विष्यंस्तत्र तत्र च नापश्यत् सर्वराज्येषु संवत्सरगणान् बहून्। ततः कनखलं गत्वा जीर्णवत्सां निरामयां ददर्श गां स्वकां धेनुं ब्राह्मणस्य निवेशने। अथ तां नामधेयेन स्वकेनोवाच सद्विजः आगच्छ सबलेत्येवं सा तु शुश्राव गौः स्वरम्। तस्य तु स्वरमाज्ञाय क्षुधार्तस्य द्विजस्य वै अन्वगात् पृष्ठतः सा गौः गच्छन्तं पावकोपमम्। योऽपि पालयते विप्रः सोऽपि गाम् अन्वगाद्रुतं गत्वा तं ऋषिमाचष्ट मम गौरिति सत्वरम्। स्पर्शिता राजसिंहेन मम दत्ता नृगेणः। तयोर्ब्राह्मणयोर्वादः महानासीद्विपश्चितोः विवदन्तौ ततोऽन्योन्यं दातारम् अभिजग्मतुः। तौ राजभवनद्वारि न प्राप्तौ नृगशासनम् अहोरात्राण्यनेकानि वसन्तौ क्रोधमीयतुः।
ऊचतुश्च महात्मानौ तावुभौ द्विजसत्तमौ क्रुद्धौ परमसन्तप्तौ वाक्यं घोराभिसंहितम् अर्थिनां कार्यसिद्ध्यर्थं यस्मात् त्वं नैषि दर्शनम् अदृश्यः सर्वभूतानां कृकलासो भविष्यसि बहुवर्षसहस्राणि बहुवर्षशतानि च श्वभ्रेऽस्मिन् कृकलासो वै दीर्घकालं वसिष्यसि उत्पत्स्यते हि लोकेऽस्मिन् यदूनां कीर्तिवर्धनः वासुदेव इति ख्यातः लोके पुरुषविग्रहः स ते मोक्षयिता राजन् तस्माच्छापाद्भविष्यति कृता च तेन कालेन निष्कृतिस्ते भविष्यति भारावतरणार्थं हि नरनारायणावुभौ उत्पत्स्येते महावीर्यौ कलौ युग उपस्थिते एवं तौ शापमुत्सृज्य ब्राह्मणौ विगतज्वरौ तां गां हि दुर्बलां वृद्धां ददतुर्ब्राह्मणाय वै एवं स राजा तं शापम् उपभुङ्क्ते सुदारुणम् कार्यार्थिनां विमर्दो हि राज्ञां दोषाय कल्पते तच्छीघ्रं दर्शनं मह्यम् अभिवर्तन्तु कार्यिणः सुकृतस्य हि कार्यस्य फलं नापैति पार्थिवः तस्माद्गच्छ प्रतीक्षस्व सौमित्रे कार्यवान् जनः इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 53 सर्गः।